इदानीम् एतस्मिन् अवधौ वयं सरलसंस्कृतम् इति विषये किञ्चित् चिन्तयामः। यथा वयं संस्कृतेन सर्वदा वदामः, तदा यदि अस्माभिः किमपि संस्कृतेन उक्तं तत् जनैः यदि न ज्ञातम्, अर्थः न अवगतः, तर्हि प्रयोजनं न भवति। भाषायाः उद्देशः विचारप्रकटनम्, अन्यं प्रति अस्माकम् अभिप्रायस्य प्रापणम्। यदुक्तं तत् सः यदि न अवगच्छति तर्हि कथनस्य प्रयोजनं न भवति। अतः अस्माभिः तथा वक्तव्यं यथा सः अवगच्छेत्। यदि तेन अवगन्तव्यं तर्हि तस्य स्तरानुगुणम् अस्माभिः भाषणं करणीयं भवति। अहं तु बहून् विषयान् जानीयाम्, बहून् शब्दान् जानीयाम्, प्रौढप्रयोगान् जानीयाम्। तत् यत् अहं जानामि तदहं वक्तुं गच्छामि तर्हि तस्य बोधः न भवति। येषां शब्दानां प्रयोगेण तस्य बोधः भवेत्, अवगमनं भवेत्, तेषां शब्दानां द्वारा एव मया भाषणं करणीयं। तर्हि भाषणं सफलं भवति, अन्यथा प्रयोजनं न भवति। तर्हि तदर्थम् अस्माभिः सरलेन संस्कृतेन वक्तव्यम्। भाषादृष्ट्या तावत्, संस्कृतभाषादृष्ट्या तावत् अद्य सर्वे लोकाः बालाः, प्रौढाः अपि भाषादृष्ट्या बालाः एव। तर्हि अस्माभिः कया भाषया भाषणीयं? बालभाषया भाषणीयम्। बालानां संस्कृतभाषया भाषणीयम्। सरलम् इति एषः शब्दः यः अस्ति सः सापेक्षः शब्दः। व्यक्त्यनुगुणं सरलं भिन्नं भिन्नं भवति। तर्हि सरलसंस्कृतम् इत्यस्य मानदण्डः कः, मापिका का इति प्रश्नः भवति। तर्हि प्रकृतस्थितौ सामान्य अनधीतसंस्कृताः अपि यां भाषां श्रुत्वा सामान्य अर्थबोधं कुर्युः सा भाषा सरलभाषा इति अस्माभिः मन्तव्यं भवेत्। मानदण्डः तर्हि अनधीतसंस्कृतः लोकः, तस्य अवगमन योग्या भाषा इति। तर्हि तादृशं सरलं संस्कृतं किम्, कीदृशम् इति प्रश्नः। तर्हि तच्चिन्तनात् पूर्वं किमर्थम् इत्यपि चिन्तयामः किञ्चित्। सरलसंस्कृतं किमर्थम्? जनानां तु संस्कृताध्ययनस्य उद्देशः लोकव्यवहाराय संस्कृत अभ्यासः इति न। जनानां संस्कृताध्ययनस्य उद्देशः रामायणस्य पठनं, महाभारतस्य पठनं, भगवद्गीतायाः पठनं, उपनिषदां वेदाञ्च पठनं, वेदान्तस्य पठनं, शास्त्राणाम् अध्ययनम्। एतदर्थं जनाः संस्कृतं पठन्ति। तर्हि किमर्थं सरलं सम्भाषणं, संस्कृतसम्भाषणं, सरलं सम्भाषणं किमर्थं पाठयति, सरलभाषां किमर्थं पाठयति? भगवद्गीतायाः भाषां पाठयतु, रामायणस्य भाषां पाठयतु, कुमारसम्भवस्य भाषां पाठयतु, शास्त्राणां भाषां पाठयतु, प्रौढसंस्कृतं पाठयतु इति वदेत्। तर्हि सरलसंस्कृतम् एतदर्थं यत् प्रथमं सः यदि प्रथमदिने एव तं यदि वयं शास्त्रभाषां श्रावयामः तर्हि सः पलायनं कुर्यात्।
प्रथमं तस्य कश्चन विश्वासः भवेत्। एवम् उदाहरणं वदामि। शेक्स्पियर् नाटकं मैक्बेत् इति वा जूलियस् सीसर् इति नाटकं प्रथमकक्षायाम् इंग्लिश पाठनाय उपयुज्यते। प्रथमकक्षायाम् इंग्लिश पाठनाय शेक्स्पियर् नाटकस्य यदि प्रयोगं करोति बालस्य का स्थितिः भवेत्? तथैव वयं संस्कृतशिक्षणस्य आरम्भदशायामेव रघुवंशस्य द्वितीयसर्गं पाठयामः तर्हि छात्राणां का स्थितिः भवेत्? संस्कृतं कठिनं, मम एतद् लभ्यं न, मया लभ्यं न इति सः पुनः संस्कृतात् दूरमेव गच्छेत्। तर्हि विष्णुशर्मा किं कृतवान्? राजकुमाराणां पाठनसमये प्रथमं पञ्चतन्त्रद्वारा, लघुकाव्यद्वारा, सरलकाव्यद्वारा पाठितवान्। तथा अस्माभिः प्रथमं सरलसंस्कृतस्य प्रयोगः करणीयः। जनानाम् आत्मविश्वासनिर्माणाय, आकर्षणाय, अत्र संस्कृते एव तेषां रुचि स्थापनाय प्रथमः अंशः। द्वितीय अंशः संस्कृतस्य पुनरुज्जीवनाय किं कार्यं करणीयम् इति पृष्टे सति त्रीणि कार्याणि करणीयानि। प्रथमं तत्र त्रयाणां कार्याणां तत्र शब्दत्रयं स्मर्तव्यम् अस्माभिः। सरलं, साध्यम्, अनिवार्यम् इति। प्रथमविषयस्तावत् संस्कृतं सरलम् इति विषयस्य स्थापनं जनमानसे। इदानीं जनाः सर्वे संस्कृतं कठिनम् इति चिन्तयन्ति। रेलयाने यात्रासमये वयं संस्कृतेनैव वदामः। पार्श्वे उपविष्टः अस्माकं संस्कृतं श्रुत्वा वदति, ओ भवान् संस्कृतेन वदति वा? आम्, संस्कृतेन वक्तुं शक्यते वा? आम्, शक्यते, सर्वमस्ति। अहं तु इदं प्रथमवारं पश्यामि संस्कृतश्रवणं, संस्कृतभाषणं प्रथमवारं पश्यामि। अहमपि विद्यालये संस्कृतं पठितवान्। राम रामो राम राम रामो राम रूपाणि अहं पठितवान्। जनानां दृष्ट्या संस्कृताभ्यासः, संस्कृतपठनम् इत्युक्ते शब्दरूप रटनं, धातुरूपाणां रटनम् इत्येव अस्ति। अपि च बहु कठिनम् इति। तस्य परिवर्तनं करणीयं। सरलम् इति यदा सः जानाति तस्य आत्मविश्वासः भवति। द्वितीयं संस्कृतस्य पुनरुज्जीवनं शक्यम् इति, साध्यम्। इदानीं तु जनाः चिन्तयन्ति अन्यभाषाः सहस्रमैल अग्रे गताः सन्ति, संस्कृतं सहस्रमैल पृष्ठतः अस्ति, इतः परं न शक्यम्। न संस्कृतभाषाशिक्षणम् इत्युक्ते नूतनभाषाशिक्षणं न। भारतीयभाषासु सन्त्येव 60-70% शब्दाः संस्कृतशब्दाः। वाक्यरचना अपि संस्कृतवाक्यरचना एव इतरभाषासु सन्ति। तथैव ध्वनिव्यवस्था अपि सा एव। पुनः अस्माकं रक्तस्य कणे कणे संस्कृतभाषा अस्ति परम्पराकारणतः। पुनः बाल्यकालतः संस्कृतस्य श्रवणसंस्कारः अस्ति। मन्त्ररूपेण, श्लोकरूपेण पूजामन्दिरादिषु वयं संस्कृतं श्रुतवन्तः एव, श्रवणसंस्कारः अस्ति एव। पुनश्च शिक्षितजनानां 60% जनाः, समग्रदेशे ये शिक्षितजनाः सन्ति तेषु 60% जनाः विद्यालये संस्कृतं पठितवन्तः। तेषां संस्कृतपरोक्षज्ञानमस्ति, श्रुत्वा अवगन्तुं शक्नुवन्ति। तदिदानीं सक्रियं करणीयं, प्रत्यक्षं करणीयं, तावदेव। तदर्थं कश्चन अभ्यासः आवश्यकः। अतः संस्कृतशिक्षणं नाम नूतनभाषाशिक्षणं न। अतः संस्कृतस्य पुनः व्यवहारपथे आनयनं साध्यं। पुनः संस्कृतभाषा व्यवहारभाषा भवितुमर्हति। तृतीयम् अनिवार्यं राष्ट्रपुनरुज्जीवनाय, भारतस्य भावैक्याय, जातिमतपन्थादि विविध भेदभावनानां निवारणं कृत्वा भावैक्यस्थापनाय, राष्ट्रैक्यसम्पादनाय संस्कृतम् अनिवार्यम्। सांस्कृतिकभाषा संस्कृतभाषा
तस्याः सांस्कृतिकभाषायाः पुनरुज्जीवनेन सांस्कृतिकभारतस्य पुनरुत्थानं भवति। अतः राष्ट्रनिर्माणकार्ये सांस्कृतिकभाषायाः संस्कृतभाषायाः अनिवार्यता एतद्विषय स्थापनमपि करणीयम्। तर्हि सरलं साध्यम् अनिवार्यम् इति भावनिर्माणे सरलसंस्कृतस्य बहु महत्तमभूमिका अस्ति। तदर्थमपि अस्माभिः सरलसंस्कृतस्य प्रयोगः करणीयः। किञ्च भाषाशिक्षणदृष्ट्या अपि यत् संस्कृतशिक्षणे परिवर्तनम् आनेतव्यमस्ति, संस्कृतमाध्यमम् आनेतव्यमस्ति, तत्र छात्राणाम् आकर्षणाय, छात्रेषु रुच्युत्पादनाय, छात्रेषु विश्वासभावनिर्माणाय सरलसंस्कृतप्रयोगः करणीयः। अतः संस्कृतशिक्षणक्षेत्रे अपि सरलसंस्कृतस्य महती भूमिका अस्ति। पश्यतु, अस्माकं प्राचीनानाम् अपि सरलसंस्कृतविषये कियान् आग्रहः। वेदेष्वपि सत्यं वद, धर्मं चर, मातृदेवो भव, पितृदेवो भव इत्यादि रूपेण लघु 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 वाक्यानि सरलसंस्कृतस्य प्रत्यक्ष उदाहरणानि। पुराणेषु अपि बहु सरलप्रयोगाः सन्ति। व्याकरणमहाभाष्यं स्वीकरोतु, शाङ्करभाष्यं स्वीकरोतु, सरलभाषा। काव्येषु प्रौढभाषाप्रयोगाः आसन्। तो प्रौढभाषा अपि लभ्यते प्राचीनवाङ्मये, सरलभाषा अपि लभ्यते। भाषायाः सरलं मुखं प्रौढं मुखमपि आसीत्। तर्हि तस्य सरलसंस्कृतं प्रौढसंस्कृतं कठिनम् इति भावना कथम् आगता? संस्कृतं कठिनम् इति जनाः किमर्थं चिन्तयन्ति? विशेषतया कारणद्वयं भवितुमर्हति। प्रथमं कारणं तत्र शिक्षणविधिः, शिक्षणपद्धतिः। कया पद्धत्या संस्कृतपाठनं कुर्वन्ति? एकम् उदाहरणं वदामि। अहं यदा विद्यालये नवमकक्षायां पठामि स्म, तस्मिन् विद्यालये गणितस्य शिक्षकद्वयम् आसीत्। एकः गोपालकृष्णः इति, अन्यः सत्यनारायणः इति। गोपालकृष्णः सत्यनारायणः द्वौ अपि भिन्नभिन्नपद्धत्या पाठयन्ति स्म। आल्जिब्रा मध्ये a+b² = a² + b² + 2ab इति सूत्रं पाठयन्ति स्म। गोपालकृष्णः कथं पाठयति? प्रथमं कृष्णफलके लिखति a+b² = a² + b² + 2ab इति। अनन्तरं तस्य विवरणं करोति। गोपालकृष्णस्य पाठनविधि, प्रथमं लेखनम्, अनन्तरं व्याख्यानं। सत्यनारायणः तथा न। सत्यनारायणः प्रथमं न लिखति, मौखिकरूपेण किञ्चित् उदाहरणं वदति। इडली प्लस चटनी होल स्क्वायर्ड इज इक्वल टू इडली स्क्वायर्ड प्लस चटनी स्क्वायर्ड प्लस 2 इडली चटनी इति वदति। छात्राणाम् आनन्दः भवति। तदनन्तरं वदति यथा इडली प्लस चटनी होल स्क्वायर्ड अस्ति तथा a + b होल स्क्वायर्ड विवरणं करोति। यदा गोपालकृष्णः कृष्णफलके लिखित्वा पाठं करोति, छात्राणां सर्वेषां ओ गणितं बहु कष्टं कठिनम्, अहं गणितं न पठामि, आल्जिब्रा नैव पठामि। परन्तु सत्यनारायणः यदा इडली प्लस चटनी माध्यमेन पाठनं करोति, छात्राणां सर्वेषां संस्कृतं बहु सरलम्, अहं तदेव पठामि इति भावनिर्माणं भवति। पाठनपद्धत्या एवं भावनिर्माणं भवति, न तु वस्तुविषये। पाठनपद्धत्यापि एवं संस्कृतस्यापि पाठनविधिः। इदानीं कथं पाठयन्ति? नियमानां द्वारा पाठनं कुर्वन्ति। भाषाद्वारा व्याकरणपाठनं करणीयं, व्याकरणद्वारा भाषापाठनं न। व्याकरणपाठनम् अपेक्षितं, वयमपि इच्छामः। व्याकरणं विना भाषाशुद्धता न भवत्येव। तर्हि
व्याकरणद्वारा भाषां पाठयति वा भाषाद्वारा व्याकरणं पाठयति वा तावानेव भेदः। वयमिच्छामः भाषामाध्यमेन व्याकरणं पाठयतु इति, तत् सरलं भवति। पाठनविधि भाषां सरलां करोति। तर्हि इदानीं भाषा कठिना भवति वा भाषा प्रौढा भवति, सरला भवति, प्रौढा भवति, कठिना इति न। सर्वाः अपि भाषाः समानतया सरलाः, समानतया प्रौढाः। इंग्लिश भाषायां संभाषण इंग्लिश सरला, शेक्स्पियर इंग्लिश, साहित्यस्य इंग्लिश प्रौढा। तथैव संस्कृतेपि संभाषण संस्कृतं सरलं, साहित्य संस्कृतं तत्र प्रौढं मुखम् अपि भवति। भाषायाः मुखद्वयं, सरलमुखं प्रौढमुखं। साहित्ये अपि सरलमुखमपि भवति, प्रौढमुखमपि भवति। तर्हि अस्माभिः आरम्भस्तरे सरलमुखं प्रदर्शनीयं। सरलतः सारल्यतः प्रौढिमतां प्रति सहज आरोहणं भवेत्। तदर्थं सरलसंस्कृतस्य प्रथमप्रयोगः। तर्हि संस्कृतभारत्याः कार्यकर्तारः वयं सरलसंस्कृतम् इच्छामः, न तु सरलीकृतसंस्कृतम्। सरलसंस्कृतं सरलीकृतसंस्कृतं द्वयोर्मध्ये भेदः अस्ति। कः भेदः? सरलीकरणं नाम किञ्चित् नूतनतया निर्माणं, परिवर्तनं। सरलीकरणम् इत्युक्ते परिवर्तनम् आगतं। नियमपरिवर्तनं करोति, नूतननियमनिर्माणं करोति, अथवा विद्यमानं किञ्चित् परित्यजति, तदस्माकम् इष्टं न, नैव। सरलीकरणं नापेक्षितम्। तत्रैव इदानीमेव तत्र ये नियमाः सन्ति, ये शब्दाः सन्ति, तत्रैव यत् सरलं मुखम् अस्ति तत् स्वीकरोतु, तावदेव। सरलीकरणं न करोतु। केचन संस्कृतज्ञाः एव, प्राध्यापकाः, विद्वांसः केचन वदन्ति, संस्कृतस्य सरलीकरणम् आवश्यकम्। किं सरलीकरणं? द्विवचनस्य का आवश्यकता? द्विवचनं मास्तु। यथा अन्यभाषासु द्विवचनं कुत्र? संस्कृते अपि न आवश्यकम्। वयं संस्कृतभारत्याम् एतद् न इच्छामः। द्विवचनस्य त्यागः अस्माकम् इष्टः नैव कर्तव्यम्। द्विवचनं भाषायाः वैशिष्ट्यम्। अत्र नेत्रद्वयं, नेत्रे, कर्णौ, हस्तौ, पादौ, प्रकृत्यां द्वित्वम्, एतद् प्रकृत्याः वैशिष्ट्यं। तत् संस्कृतम् अवगच्छति। संस्कृतस्य श्रेष्ठता एषा, विशेषता, वैशिष्ट्यं। तत्र बहु किमपि काठिन्यं नास्ति द्विवचनस्य। इदानीं सप्तविभक्तिषु द्विवचनरूपाणि रामशब्दस्य रामौ, रामाभ्यां, रामयोः शब्दत्रयमेव, कष्टं नास्ति। क्रियापदेषु अपि लकारेषु अपि तत्र द्विवचनरूपाणि न तथा बहु महते श्रमाय। एवं भवितुमर्हति यत् प्रथमदिने एव वचनत्रयं न पाठयतु, प्रथमवचनं पाठयतु, एकवचनं पाठयतु, बहुवचनं पाठयतु, द्विवचनं प्रथमदिने न पाठयतु, अनन्तरदिने पाठयतु, तावदेव। कदा किं पाठनीयमिति चिन्तयितुं शक्यते, परन्तु त्यागः न उत्तमः, न करणीयः। कदाचित् जनाः एवं टिप्पणीं कुर्वन्ति। अस्माकम् आन्दोलनस्य आरम्भकाले अस्माकं कश्चन कार्यकर्ता एकस्य विदुषः समीपं गतवान्। सः विद्वान् पूर्वं समीपतः अस्माकं कार्यं न दृष्टवान्। सः अस्माकं कार्यकर्तारम् उक्तवान्, किं भोः भवन्तः द्विवचनं त्यक्तवन्तः। एषः उक्तवान्, अस्माभिः द्विवचनं न त्यक्तम्, आरम्भे न पाठयामः, अनन्तरं पाठयामः, तावदेव। प्रथमदिने एव सर्वं पाठयितुं न शक्यते, क्रमशः पाठयामः, द्विवचनं न त्यक्तम्। अनन्तरं किञ्चित् विनोदेन अपि उक्तवान्, अस्तु महोदय,
अंगीकुर्मः नाम भवान् यद् वदति यत् भवन्तः द्विवचनं त्यक्तवन्तः इति अस्तु तद् अङ्गीकृतं चेदपि अस्माभिः तु केवलं द्विवचनं त्यक्तं भवद्भिः तु वचनत्रयमपि त्यक्तं खलु तथा भवति वयं किमपि वचनं न त्यजामः तर्हि संस्कृतेपि वयं सरलसंस्कृतम् इति अपाणिनीयं किमपि न अपेक्षामहे पाणिनीयपरिधौ एव व्याकरणशुद्धं संस्कृतम् एव भवेत् सरलसंस्कृतम् इति व्याकरणशुद्धं भवेत् पाणिनीयं भवेत् इत्येव अस्माकम् अपेक्षा तर्हि सरलसंस्कृतं किमर्थम् इत्यत्र अन्ये अपि बहवः अंशाः सन्ति तस्य पाठनयोग्यता भाषाया पाठनदृष्ट्या अपि प्रथमदिने एव सर्वाणि रूपाणि सर्वान् नियमान् यथा वयं न दद्मः क्रमविभागं कुर्मः तथैव अत्रापि सरलसंस्कृतम् इति सोपानविषयः तावदेव सोपानक्रमविषयः प्रथमविषयः तर्हि सर्वदा सरलसंस्कृतेन एव वदन्ति चेत् तर्हि प्रौढसंस्कृतस्य किं भवेत् भविष्यति कालान्तरे भविष्यति लोकव्यवहारे कदापि वाङ्मयभाषा साहित्यभाषा प्रौढभाषा कदापि न भवति प्रौढभाषा साहित्ये एव भवति वाङ्मये एव भवति काव्येषु एव भवति यां कामपि भाषां स्वीकरोतु काव्यस्थ संस्कृतशैलीं भवान् जानाति भवान् अतः भवान् अपेक्षते अत्रापि व्यवहारे अपि तथैव अस्ति कश्चित् वाग्विशेषः इति कालिदासप्रयोगं भवान् जानाति इति कारणतः भवान् अपि व्यवहारे तादृशं प्रयोगं करोति जनाः न अवगच्छन्ति अपि च अहं पूर्वमेव उक्तवान् सरलम् इति सापेक्षः शब्दः भवतः दृष्ट्या तत् सरलम् अन्यस्य दृष्ट्या श्रोतुः दृष्ट्या कथं सरलम् डिम्बः कीलालं पिबति डिम्बः कीलालम् अश्नाति ये वाक्यप्रयोगं करोति डिम्बः कीलालम् अश्नाति इत्युक्ते किम् इति सः न अवगच्छेत् छात्रः ओ कः अर्थः न जानामि शिशुः दुग्धं पिबति इति वदतु अवगच्छति शिशुः क्षीरं पिबति इति वदतु अवगच्छति वाक्यद्वयस्य अर्थः समानः द्वितीयवाक्यं शिशुः क्षीरं पिबति इति अथवा शिशुः दुग्धं पिबति एतत् सरलं भवति तादृशस्य सरलस्य संस्कृतस्य प्रयोगः करणीयः अपरमपि किमर्थम् इत्यत्र सरलसंस्कृतं किमर्थं वयं संस्कृताभिमानिनः संस्कृतस्य कां स्थितिम् अपेक्षामहे पुनः संस्कृतभाषा व्यवहारभाषा भवेत् इति केचन वदन्ति न संस्कृतं व्यवहारभाषा भवति चेत् पुनः अपरप्राकृतभाषा निर्माणं भवेत् अपभ्रंशः भवेत् व्यवहारे दोषाः भवन्ति जनानां भाषणे सामान्यदोषाः बहु भवन्ति कालक्रमशः संस्कृतम् असंस्कृतं भवेत् पुनः एकप्राकृतभाषा निर्माणं भवेत् अतः संस्कृतेन व्यवहारः न कर्तव्यः इति कथयितारः अपि केचन लभ्यन्ते तत्र संस्कृतं साहित्यभाषा परिष्कृता भाषा अतः सा वाङ्मये एव तिष्ठेत् इति कथयितारः केचन तद्विषये अपि अस्माकं कश्चन ज्येष्ठकार्यकर्ता उक्तवान् अस्तु नाम वयं संस्कृतेन सरलसंस्कृतेन भाषणं व्यवहारं कुर्मः अस्तु नाम कालक्रमशः अपभ्रंशः भवति अस्तु नाम कालक्रमशः अस्माभिः व्यवह्रियमाणं संस्कृतम् अपभ्रष्टं सत् पुनः किञ्चित् प्राकृतम् अथवा अपभ्रंश निर्मितः
तथापि भवदीयं तत् श्रेष्ठं शुद्धं संस्कृतं ग्रन्थेषु भवत्येव किल, का हानिः, तत्कुत्रापि न गच्छति, अतः अपि चिन्तनकार्य इति। परन्तु वयं तद् नापेक्षामहे, तद् न भविष्यति च तथा। व्याकरणमहाभाष्ये एव तस्य प्रश्नस्य उत्तरमुक्तं, कूपखननन्यायः दर्शितः। कूपखननसमये यः खननकर्ता अस्ति तस्य शरीरे मृतः तत्र लेपनं भवति, मलिनं शरीरं पुनः तत्रैव प्राप्तेन जलेन प्रक्षालितं यथा भवति, तथा भाषणकर्ता यद्यपि आरम्भे दोषान् करोति, गच्छता कालेन ज्ञानेन सः स्वभाषादोषान् परिष्करोति। सः अनुभवः अपि, अस्माकमपि स एव अनुभवः। ये भाषण आरम्भकाले दोषान् कुर्वन्ति, परन्तु गच्छता कालेन तेषां भाषा पुनः परिष्कृता शुद्धा भवति। तर्हि तत्र सरलसंस्कृतप्रयोगेण साहित्यभाषा अथवा प्रौढभाषा सुन्दरी भाषा नष्टा भवति इति न मन्तव्यम्। तदर्थम् एतद् सोपानं भवति, उत्तमसोपानं भवति, प्रथमसोपानं भवति। सरलसंस्कृतज्ञानेन प्रौढसंस्कृत अध्ययने सारल्यं भवति, शास्त्राध्ययने सारल्यं भवति। पश्यतु, एकेपि छात्राः सम्यक् संस्कृतेन भाषणसमर्थाः ते शास्त्रपङ्क्तीनां स्मरणे अपि समर्थाः भवन्ति, यतः भाषाव्यवस्था अत्र तैः स्वीकृता भवति इति कारणेन। अद्य किमर्थं